महाशिल्पी। सहस्रवर्षेभ्यः पूर्वं कस्मिंश्चित् ग्रामे महाशिल्पी कश्चित् आसीत्। तेन अनेकानि सभाभवनानि मन्दिराणि च निर्मितानि आसन्। केषुचित् एव दिनेषु सः देशविदेशेषु प्रसिद्धः जातः आसीत्। तस्मिन् समये एव नागलोके नागराजस्य प्रासादभित्तिः भूकम्पात् विदीर्णा जाता। एतस्य पुनर्निर्माणार्थं भूलोकस्य एषः महाशिल्पी आह्वातव्यः इति नागराजः निर्णीतवान्। तां वार्तां ज्ञातवान् शिल्पी बृहतः प्रासादस्य निर्माणं कर्तुं मया अवकाशः प्राप्तः इति चिन्तयन् सन्तोषेण नागलोकं गतवान्। केषुचित् एव दिनेषु नागराजस्य शिल्पिनः च मैत्री गाढा जाता। नागराजस्य परिवारेण कुटुम्बजनैः च सह तस्य उत्तमबान्धव्यं सम्पन्नम्। भोजनवसत्यादीनां विषये किञ्चिद् अपि लोपः न अनुभूतः तेन। तथापि गच्छता कालेन गृहस्य स्मरणम् अधिकं जातं तस्य। वैभवपूर्णपरिसरे जीवनं कुर्वन् अपि सः लघुगृहे वसतां पत्न्यादीनां स्मरणतः पीडितः जातः। तेषां परिस्थितिः कथम् अस्ति इति ज्ञातव्यम् इति प्रबला इच्छा उत्पन्ना तस्य मनसि। एकस्मिन् दिने शिल्पी नागराजम् उद्दिश्य, राजन्, एतेषु दिनेषु मम गृहस्य स्मरणं पुनः पुनः भवति। मम ग्रामस्य परिस्थितिः कथम् अस्ति इति कृपया विचार्य वदति वा इति पृष्टवान्। सत्यम् एव वदामि इति चिन्तितवान् नागराजः उक्तवान्, भवतः ग्रामपरिसरे बहुदिनेभ्यः वृष्टिः न आगता। तत्र दुर्भिक्षः आपतितः अस्ति इति। तर्हि तत्र वृष्टिं करोतु इति उक्तवान् शिल्पी। तत् असाध्यम्। कस्मिन् स्थले कदा दुर्भिक्षः भवेत् इति सर्वं पूर्वम् एव निश्चितं भवति। इतोपि 99 दिनानि यावत् भवतः ग्रामे दुर्भिक्षः भविष्यति इति उक्तवान् नागराजः। तस्य वचनं श्रुत्वा शिल्पी महतीं चिन्तां प्राप्तवान्। मम ग्रामीणाः बन्धुमित्राणि च आहारेण विना बहु कष्टम् अनुभवन्ति सन्ति इति भावना तस्य मनसि आगता। ते सर्वे आहारस्य अभावात् शुष्कपर्णानि खादन्तः म्रियमाणाः सन्ति इति ऊहा कृता शिल्पिना। नागराज, भवन्तं प्रार्थयामि, अस्माकं ग्रामे वृष्टिं करोतु। जलाभावात् मम ग्रामस्य जनाः बहु कष्टम् अनुभवन्तः मरणं प्राप्नुवन्ति इति उद्वेगमिश्रितस्वरेण उक्तवान् शिल्पी। महाशिल्पिन्, तेषां विषये किमर्थं चिन्तयति भवान्? मम गृहस्य कार्यं समापयतु। ततः अहं भवते प्रभूतं धनं पारितोषिकरूपेण दास्यामि। यावत् इच्छति तावत् रत्नानि सुवर्णरजतादीनि च दास्यामि। ततः भवान् आजीवनं राजभोगम् अनुभवितुं शक्नोति इति उक्तवान् नागराजः। मह्यं तु वृष्टिः एव आवश्यकी, न तु धनम्। अस्माकं ग्रामे सर्वेषाम् अपि वृष्टेः आवश्यकता अस्ति। यदि भवतः जनाः एव एतस्मिन् परिस्थितौ अभविष्यन् तर्हि भवान् निश्चिन्ततया आस्थास्यत् किम् इति खेदेन पृष्टवान् शिल्पी। माम् अनावश्यकरूपेण न कोपयतु। इदानीं वृष्टिः सर्वथा न भविष्यति इति उक्त्वा ततः निर्गतवान् नागराजः। शिल्पी गृहगमनार्थं सन्नाहम् आरब्धवान्। एतं विषयं ज्ञातवान् नागराजः शिल्पिनं समीपम् आगत्य, निष्कारणं किमर्थं कुपितः भवति भवान् इति पृष्टवान्। तथा न नागराज, ग्रामं गत्वा तत्रत्या परिस्थितिः मया ज्ञातव्या एव अस्ति इति उक्तवान् शिल्पी। कः तत्र? एतं दुष्टं बध्नन्तु तावत् इति सेवकान् आज्ञापितवान् नागराजः।
अनुक्षणं तस्य सेवकाः शिल्पिनं परितः स्थितवन्तः। इदानीं वदतु, भवान् मम प्रासादस्य समीकरणं समापयति उत न इति पृष्टवान् नागराजः। भवान् मम ग्रामे वृष्टिं करोतु उत न इति वदतु आदौ इति प्रतिप्रश्नं कृतवान् शिल्पी। तत्कार्यं न करोमि इति पूर्वमेव उक्तवान् अस्मि किल इति उक्तवान् नागराजः। तर्हि एतत् कार्यम् अहमपि न करोमि इति उक्तवान् शिल्पी। एतं नीत्वा एतस्य शिरः इति उक्त्वा वचनं स्थगितवान् नागराजः। एतस्य शिरच्छेदः यदि भटैः क्रियते तर्हि मम प्रासादस्य समीकरणं स्थगितं भविष्यति इति स्मृत्वा अनुक्षणं सः एतं शिल्पिनं त्यजन्तु इति दीर्घं निश्वसन् उक्तवान्। एतेन शिल्पिनः प्राणाः रक्षिताः, किन्तु तस्य परिस्थितिः तु उत्तमा न जाता। तं नागलोकात् बहिः गन्तुं न त्यक्तवन्तः नागभटाः। तस्य ग्रामे दुर्भिक्षपीडा तु अनुवर्तमाना एव आसीत्। शिल्पी एकदा एकत्र उपविश्य अग्रे किम् इति यदा चिन्तयन् आसीत् तदा तस्य दृष्टिः प्रासादस्य एकस्य महास्तम्भस्य उपरि अपतत्। शिल्पी अनुक्षणम् उत्थाय तं स्तम्भं क्रकचेन कर्तयितुम् उद्युक्तः अभवत्। स्तम्भे कम्पनम् आरब्धम्। तदा नागराजः धावन् आगत्य स्थगयतु स्थगयतु कृपया इति प्रार्थितवान्। तर्हि वृष्टिं करोतु भवान् मम ग्रामे इति उक्तवान् शिल्पी। वृष्टिं करोमि इति उक्तवान् नागराजः। वृष्टिं करोमि इति उक्त्वा अतिवृष्टिं न करोतु। यावत् आवश्यकं तावदेव भवेत् वृष्टिः, स्मरतु तावत् इति उक्तवान् शिल्पी। नागराजः स्वस्य उत्तरीयेण एव शिल्पिनम् आच्छाद्य भवान् ग्रामं गत्वा सुभिक्षयुक्ततां दृष्ट्वा आगच्छतु इति उक्तवान्। शिल्पी भूलोकम् आगतवान्। सः स्वग्रामे जातां वृष्टिं, तेन सन्तुष्टान् जनान् च दृष्टवान्। परन्तु ग्रामजनानां दृष्टिगोचरः न जातः सः। ग्रामजनाः तस्मिन् अवसरे केवलम् एकं सर्पं दृष्टवन्तः तावदेव। हन्त कियान् महान् सर्पः इति सर्वे आश्चर्यसूचकानि वचनानि उक्तवन्तः। एतेन सर्पेण एव वृष्टिः आनीता। एतस्मै एकं देवालयं निर्मास्यामः इति चिन्तितवन्तः ते एकस्य देवालयस्य निर्माणम् अपि कृतवन्तः। ततः ग्रामः सुभिक्षः जातः। शिल्पी नागलोकं गत्वा नागराजम् उद्दिश्य, मां वञ्चयित्वा सर्परूपेण भवान् प्रेषितवान्। तान् द्रष्टुं केवलं शक्तवान् अहं, परन्तु सम्भाषितुं न इति उक्तवान्। भवान् दुराग्रही अस्ति, अतः एव अहं जागरूकताम् आश्रितवान्। इदानीम् अहं मम वचनं पालितवान्। भवान् स्वस्य कार्यं पूर्णं करोतु इति उक्तवान् नागराजः। शिल्पी स्ववचनानुसारम् अत्यन्तं सुन्दरं प्रासादं निर्मितवान्। प्रासादप्रवेशार्थम् आगतस्य इन्द्रस्य मनसि अपि असूया उत्पन्ना। नागराजः शिल्पिने प्रभूतम् ऐश्वर्यादिकं दत्त्वा तं ग्रामं प्रेषितवान्। तस्य परिचिताः तं दृष्ट्वा, एतावन्ति दिनानि कुत्र गतवान् आसीत् भवान्? अत्र कीदृशः दुर्भिक्षः आसीत् इति भवान् जानाति किम्? कश्चित् देवसर्पः वृष्टिकारणं जातः। तस्य कृते एकं देवालयं निर्मितवन्तः वयं, परन्तु इदानीं सः सर्पः कुत्रापि गतवान् अस्ति इति उक्तवन्तः। अहम् एव सर्पः आसम् इति उक्तवान् शिल्पी। अनेकजनाः तस्य वचने न विश्वसितवन्तः। सः ग्रामे सर्वान् उद्दिश्य स्वस्य अनुभवान् उक्तवान्। तदा ते न केवलम् एतस्य वचने विश्वासं प्रदर्शितवन्तः, अपि च एतस्य विषये बहु अभिमानं प्रदर्शितवन्तः। तदनन्तरं सः ग्रामः नागपुर नाम्ना प्रसिद्धः अभवत्। कथा समाप्ता।